ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृद्विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। विश्वेश्वरं साम्बमूर्तिं प्रणिवत्ति गिरां गुरुं टीकां शिष्यहितां कुर्वेत् तर्कसङ्ग्रहदीपिकाम्। तर्हि एतावत्पर्यन्तं लक्षणविचारः जातः। तर्हि ततः परं तर्हि गुणवत्वं वा द्रव्यसामान्यलक्षणम् इत्युक्तं खलु। तर्हि इदानीं गुणवत्वम् इदं द्रव्यसामान्यलक्षणं सम्भवति वा न वा इति चेदुच्यते ननु गुणवत्वं न द्रव्यलक्षणम् आद्यक्षणे उत्पन्नि विनष्टे घटे च अव्याप्तिरिति। आद्यक्षणे यतः उत्पन्नं द्रव्यं क्षणम् अगुणम् अक्रियं च तिष्ठति इति न्यायः अस्ति। किमर्थम् अङ्गीकर्तव्यम् इदम्? उत्पन्नद्रव्यम् एकं क्षणं यावत् गुणरहितं क्रियारहितं च भवेत् इति किमर्थम् अङ्गीकर्तव्यम्? न अङ्गीक्रियते चेत् नाम गुणद्रव्योर्मध्ये भेदः नास्ति, तदपि नाम आश्रय आस्पदीकरणं नास्ति। गुणं प्रति द्रव्यं किम्? गुणं प्रति द्रव्यम् अधिकरणम्। अधिकरणं केवलं वा? समवायिकारणं नास्ति वा? आं, समवायिकारणं। तर्हि कारणलक्षणं किम्? कारणं कार्यनियतपूर्ववृत्तिकारणं। तर्हि कार्य अव्यवहितप्राक्षणवृत्तित्वं कारणस्य अपेक्षते। यदि गुणः कार्यं तर्हि गुणं प्रति द्रव्यं यदि समवायिकारणम् इति वक्तव्यं तर्हि गुण अव्यवहितप्राक्षणवृत्तित्वं द्रव्यस्य अपेक्षते। यदि उत्पत्तिक्षणे एव गुणः अपि अङ्गीक्रियते द्रव्ये तर्हि किं भवति? तत्र गुणनिरूपितकारणत्वं समवायिकारणत्वं द्रव्यस्य न स्यात्। अतः उत्पत्तिक्षणावच्छिन्ने घटे नाम उत्पत्तिक्षणावच्छिन्नघटः नाम उत्पत्तिक्षणे यः घटः भवति सः उत्पत्तिक्षणावच्छिन्नः घटः इत्युच्यते। तर्हि तस्मिन् घटे गुणः न भवेत्। तदानीमेव द्वितीयक्षणे उत्पत्स्यमान गुणं प्रति द्रव्यस्य कारणत्वं सिद्ध्यति। अतः आद्यक्षणे घटे तत्र द्रव्ये वा कुत्रचित् गुणः नैव भवति इति एकः। द्वितीयं भवति उत्पन्नविनष्टघटः। उत्पन्नविनष्टघटः नाम तत्र क्रियातः विभागः, ततः पूर्वदेशसंयोगनाशः, ततः उत्तरदेशसंयोगः इति प्राग् एकवारम् इदम् आगतं। क्षणप्रक्रिया एका उक्ता। तर्हि संयोगः यदि यत्र क्वापि उत्पादनीयः अथवा उत्पद्यते चेत् तत्र संयोगः क्रियाजन्यः भवेत् अथवा संयोगजन्यः वा भवेत् इति पूर्वम् आगतं न्यायबोधिन्यां। तर्हि क्रियाजन्यः भवति संयोगः आदौ। तर्हि तत्र क्रियाजन्यः कथं भवति इत्युक्तौ तत्र इयं क्षणप्रक्रिया किं क्रिया आदौ क्रिया, ततः विभागः, ततः पूर्वदेशसंयोगनाशः, ततः उत्तरदेशसंयोगः। इदानीं घटं प्रति असमवायिकारणं किं? कपालद्वयसंयोगः। घटं प्रति असमवायिकारणं भवति कपालद्वयसंयोगः। तर्हि सोऽपि संयोगः। तर्हि तत्र तादृशसंयोगं प्रति क्रियाकारणं भवेत्। तर्हि कपाले आदौ आदिक्षणे नाम प्रथमक्षणे क्रिया, ततः विभागः, ततः पूर्वदेशसंयोगनाशः नाम पूर्वं कपालः यत्र आसीत् तेन सह तस्य संयोगस्य नाशः, ततः उत्तरदेशसंयोगः द्वितीयकपालेन सह प्रथमकपालस्य यः संयोगः सः संयोगः किम् असमवायिकारणरूपः इति कृत्वा पञ्चमक्षणे घटः उत्पद्यते। इदम् अवगतम्? तर्हि इदानीम् उत्पत्तिक्षणावच्छिन्न उत्पत्तिविनष्टघटः नाम किम् इति चेत् सः घटः प्रथमक्षणे उत्पन्नः द्वितीयक्षणे नष्टः।
नाम द्वितीयक्षणे घटः यत्र न तिष्ठति सः उत्पन्नविनष्टघटः इति उच्यते। तत् कथं भवति इत्युक्तौ घटस्य उत्पत्तौ कपालद्वयमपेक्षते। तर्हि प्रथमे कपाले घट उत्पादिका क्रिया उत्पद्यते। किं? घट उत्पत्ति जननानुकूला उत्पत्त्यनुकूला क्रिया काचित् उत्पद्यते। ततः तृतीय क्षणे द्वितीये कपाले घटनाशजनिका क्रिया उत्पद्यते। कथम् इति चेत् तत्र प्रथमक्षणे प्रथमकपाले क्रिया, द्वितीयक्षणे प्रथमकपाले विभागः, तृतीयक्षणे प्रथमकपाले पूर्वदेशसंयोगनाशः, द्वितीयकपाले पुनः क्रिया, द्वितीयकपाले पुनः तत्र क्रिया, चतुर्थक्षणे उत्तरदेशसंयोगः प्रथमकपाले, द्वितीयकपाले विभागः, पंचमक्षणे किं न अत्र द्वितीयक्षणे इत्येव वक्तव्यम्। तदानीमेव सम्यक् भवति। तर्हि इदानीं पश्यतु, पुनः पश्यामः। प्रथमक्षणे प्रथमकपाले क्रिया, द्वितीयक्षणे प्रथमकपाले विभागः, द्वितीयकपाले पुनः क्रिया, तृतीयक्षणे प्रथमकपाले पूर्वदेशसंयोगनाशः, द्वितीयकपाले विभागः, चतुर्थक्षणे प्रथमकपाले उत्तरदेशसंयोगः, द्वितीयकपाले पूर्वदेशसंयोगनाशः। एवमेव खलु, पूर्वदेशसंयोगनाशः। चतुर्थक्षणे पंचमक्षणे घटस्य उत्पत्तिः पूर्वदेशसंयोग मास्तु मया कन्फ्यूस् कृतं वा? तर्हि पूर्वोत्पन्नमेव सम्यक् अस्ति। तर्हि उत्तरदेशसंयोगः भवति अस्माकं। इदानीम् एकं कुर्मः। अत्र अहमेकम् इदं साधयामि, तदा भवतां किञ्चित् सौलभ्यं स्यात्। अत्रैव भवेत् खलु किमपि। अत्र क्रिया खलु। इदानीम् एतादृशमेव क्रिया अस्ति अत्र। तदुत्तरम् अत्र
आचार्य स्क्रीन् न दृश्यते मम कृते। न दृश्यते वा? न वैट् बोर्ड् किमपि न दृश्यते वा? नैव दृश्यते महोदय। दृश्यते दृश्यते खलु? महोदय। किञ्चित् त्वया इदं टागल् कर्तव्यं स्यात्। तथा किमपि न भवति आचार्य। तर्हि ताभ्यां कथं दृश्यते? न जाने, तथा किमपि न कृतं मया। बोर्ड तुम लोगों को कैसा दिख रहा है? महोदय व्हाइट बोर्ड दृश्यते लैपटॉप उपरि। हाँ, लैपटॉप एवं त्वया मोबाइल मध्ये खलु? आमाम्। अतः क्लेशः स्यात्। अमृता, त्वया कथं लैपटॉप मध्ये वा अहं कथम् अस्ति? नास्ति महोदय, मोबैल् एव। मोबाइल मध्ये दृश्यते? आं महोदय, दृश्यते। अरे अहं लेफ्ट् कृत्वा पुनः आगच्छामि वा? पश्यतु। आम्। इदम् अवगतं? ज्ञानं दृश्यते वा? न आचार्य। भवतु। भवतु। इदानीं क्रियातः विभागः, विभागात् पूर्वदेशसंयोगनाशः, ततः उत्तरदेशसंयोगः, ततः घटोत्पत्तिः। एकं निमिषम्, अन्यथा अहं कैन्वा मध्ये पश्यामि। इदं दृश्यते वा? आचार्य दृश्यते। आम्, इदं दृश्यते। भवतु। तर्हि अत्र क्रिया विभागः संयोगनाशः तत्र घटोत्पत्तिः। तर्हि इदानीं क्रिया विभागः
उत्तरदेशसंयोगः एव घटनाशः। तर्हि अत्र कथं भवति इत्युक्ते इदानीं पश्यन्तु, इदानीं प्रथमकपालः रेड् भवति, प्रथमकपालः ब्लू भवति, द्वितीयकपालः। तदानीं प्रथमक्षणे क्रिया विभागः पूर्वदेशसंयोगनाशः यदा तस्मिन् क्षणे द्वितीयकपाले क्रिया तत्र विभागः प्रथमकपाले उत्तरदेशसंयोगः पंचमक्षणे घटोत्पत्तिः तदानीं पूर्वदेशसंयोगनाशः तदुत्तरम् उत्तरदेशसंयोगरूप घटनाशः। तर्हि एवं भवति उत्पन्नविनष्टघटः इति इत्यस्य अयं भवति, इदं भवति अत्र उदाहरणम्। अत एव तत्र व्याख्याने पश्यामश्चेत् यादृशद्रव्यारम्भकसंयोगजनकक्रियोत्पत्तेः तृतीयक्षणे अवयवान्तरे तादृशसंयोगनाशिका क्रिया जाता इति उक्तं। नाम घटोत्पत्त्यनुकूला क्रिया यस्मिन् क्षणे उत्पन्ना ततः तृतीयक्षणे द्वितीयकपाले यदि क्रिया यदा उत्पद्यते तदा अत्र घटनाशः भवति। एवं अत्र क्षणप्रक्रिया तत्र ज्ञातव्या। तर्हि अत्र कथमस्ति, घटः एकस्मिन्नेव क्षणे तिष्ठति, घटः एकस्मिन्नेव क्षणे तिष्ठति। तर्हि यस्मिन् क्षणे घटः तिष्ठति तस्मिन् क्षणे गुणः नैव सम्भवति, यतः उत्पन्नं द्रव्यं क्षणम् अगुणमक्रियं च तिष्ठति इति न्यायेन। तर्हि किं जातं, तर्हि तस्मिन् क्षणे गुणस्य उत्पत्तौ नाम तत्र न सम्भवति। द्वितीयक्षणे तु घटः नष्टः। तर्हि द्वितीयक्षणे घटः नष्टश्चेत् तत्र समवायिकारणस्य अभावात् गुणस्य उत्पत्तौ तत्र इदम् अवकाशः एव नास्ति इति कृत्वा एतादृशस्थले अयम् उत्पन्नविनाशघटः इत्युच्यते। तर्हि एतादृशस्थले किमस्ति, गुणवत्वं न सम्भवति। यथा उत्पत्तिक्षणावच्छिन्ने घटे गुणवत्वं न सम्भवति तद्वत् उत्पन्नविनष्टे घटे अपि गुणवत्वं न सम्भवति इत्यतः एतादृशस्थले च अव्याप्तिः गुणवत्वम् इति द्रव्यसामान्यलक्षणस्य अव्याप्तिः इति अत्र उच्यते। तर्हि एकं निमिषम्। तर्हि ननु गुणवत्वं न द्रव्यलक्षणम् आद्यक्षणे उत्पन्नविनष्टे घटे च अव्याप्तिरिति चेन्न गुणसमानाधिकरण सत्ता भिन्नजातिमत्वस्य विवक्षितत्वात्। किमस्ति, अतः द्रव्यसामान्यलक्षणं किमिदानीं गुणसमानाधिकरण सत्ता भिन्नजातिमत्वम्। तर्हि अत्र कुत्र किं विशेषणम् इति वक्तुं शक्नुवन्ति वा? गुणसामानाधिकरण्यमस्ति। गुणसामानाधिकरण्यं कुत्र? सत्तायां वा, सत्ताभिन्ने वा, सत्ताभिन्नजातौ वा? सत्तायां वा? गुणसमानाधिकरण्यं जातौ गुणसमानाधिकरण जातिमत्वम् इति आदौ। सा जातिः कीदृशी? सा जातिः सत्ताभिन्ना भवेत्। तर्हि गुणसमानाधिकरणा या सत्ताभिन्ना जातिः तादृशजातिमत्वम् इति प्रकृते लक्षणं। किमर्थम् एवं वक्तव्यं? सत्ता गुणसमानाधिकरण सत्ताभिन्ना जातिः का जातिर्भवति? गुणः कुत्र अस्ति? गुणे अस्ति? द्रव्ये।
गुणः द्रव्ये अस्ति, तत्र विद्यमाना जातिः का? द्रव्यत्वजाति। द्रव्यत्वजाति। द्रव्यत्वजातिः। एवं सत्ता अपि जातिरस्ति खलु? एवम्। आम्। किन्तु किमर्थं सत्ता भिन्नत्वं प्रकृते निवेशितम्? सत्ता भिन्नत्वं न निवेश्यते चेत् गुणसमानाधिकरणा जातिः सत्ता जातिः। तादृशसत्तारूपजातिमत्वम् उच्यते चेत् कः क्लेशः? सत्तारूपजातिमत्वं नाम द्रव्ये विद्यते, गुणे विद्यते, सर्व पदार्थेषु कुत्र विद्यते? अन्यत्र सप्तपदार्थेषु सप्तपदार्थेषु अस्ति वा? न, षट्सु पदार्थेषु। ऐ षट्सु अस्ति वा? तर्हि मूलं न स्मर्यते इत्यर्थः। किम् अमृता? सत्ता कुत्र अस्ति? सत्ता कुत्र अस्ति? न स्मर्यते महोदय। अमृता? अतः उच्यते प्रत्यहं तर्कसङ्ग्रहस्य पारायणं कर्तव्यम् इति। सप्ताहे एकं दिनं दिनद्वयं पठ्यते चेत् एवमेव भवति। भवतु तर्हि तद् स्मर्यताम्। सूत्रमेव भवतु पाठः। तावत्।